ओम श्री गुरुभ्यो नमः। ओम श्री गुरुभ्यो नमः। श्री कृष्णाय परमात्मने नमः। श्रीमद्भगवद्गीता अथ तृतीयोऽध्यायः कर्मयोगः। Very good. Okay. Now that is chapter 3, 14th words we are practicing. Annad bhavanti अन्नात् भवन्ति bhutani. भूतानि। Annad bhavanti bhutani. अन्नात् भवन्ति भूतानि। Annad bhavanti bhutani. अन्नात् भवन्ति भूतानि। Okay, 3 times. अन्नात् भवन्ति भूतानि। अन्नात् भवन्ति भूतानि। अन्नात् भवन्ति भूतानि। Parjanya. पर्जन्या पर्जन्यादन्न पर्जन्यादन्न संभवः सम्भवः। पर्जन्यादन्न संभवः पर्जन्यादन्न सम्भवः। पर्जन्यादन्न संभवः पर्जन्यादन्न सम्भवः। 3 times. पर्जन्यादन्न सम्भवः। पर्जन्यादन्न सम्भवः। पर्जन्यादन्न सम्भवः। अन्नात् भवन्ति भूतानि पर्जन्यादन्न संभवः. अन्नात् भवन्ति भूतानि पर्जन्यादन्न सम्भवः। Parjanya, then these two are not separate. Okay. Parjanyadhan, Parjanyadanna. Okay. Parjanyadanna sambhavaha. Parjanyadanna sambhavaha. पर्जन्यादन्न सम्भवः। अन्नात् भवन्ति भूतानि पर्जन्यादन्न सम्भवः। Okay. 3 times will you tell once again? Annad bhavanti bhutani parjanyadanna sambhavaha. अन्नात् भवन्ति भूतानि पर्जन्यादन्न सम्भवः। अन्नात् भवन्ति भूतानि पर्जन्यादन्न सम्भवः। Very good. यज्ञात् भवति यज्ञात् भवति यज्ञात् भवति 3 times. यज्ञात् भवति यज्ञात् भवति यज्ञात् भवति यज्ञात् भवति पर्जन्यः यज्ञात् भवति पर्जन्यः। यज्ञात् भवति पर्जन्यः. यज्ञात् भवति पर्जन्यः। I can also say Parjanya, but Parjanya is perfect. Okay. यज्ञात् भवति पर्जन्यः. यज्ञात् भवति पर्जन्यः। यज्ञः कर्म समुद्भवः. यज्ञः कर्म समुद्भवः। यज्ञः कर्म समुद्भवः. यज्ञः कर्म समुद्भवः। यज्ञः कर्म समुद्भवः. यज्ञः कर्म समुद्भवः। Okay, 3 times. यज्ञः कर्म समुद्भवः। यज्ञः कर्म समुद्भवः। यज्ञः कर्म समुद्भवः। Okay. यज्ञात् भवति पर्जन्यः. यज्ञः कर्म समुद्भवः. यज्ञात् भवति पर्जन्यः. यज्ञः कर्म समुद्भवः. यज्ञात् भवति पर्जन्यः।
यज्ञः कर्म समुद्भवः यज्ञात् भवति पर्जन्यः यज्ञः कर्म समुद्भवः Okay. We will say the entire shlokam. अन्नात् भवन्ति भूतानि पर्जन्यादन्न सम्भवः यज्ञात् भवति पर्जन्यः यज्ञः कर्म समुद्भवः अन्नात् भवन्ति भूतानि पर्जन्यादन्नसम्भवः यज्ञात् भवति पर्जन्यः यज्ञः कर्म समुद्भवः very good. यज्ञः कर्म समुद्भवः. Once again I will repeat. अन्नात् भवन्ति भूतानि पर्जन्यादन्न सम्भवः यज्ञात् भवति पर्जन्यः यज्ञः कर्म समुद्भवः अन्नात् भवन्ति भूतानि पर्जन्यादन्नसम्भवः यज्ञात् भवति पर्जन्यः यज्ञः कर्म समुद्भवः अन्नात् भवन्ति भूतानि पर्जन्यादन्नसम्भवः यज्ञात् भवति पर्जन्यः यज्ञः कर्म समुद्भवः One more time. अन्नात् भवन्ति भूतानि पर्जन्यादन्नसम्भवः यज्ञात् भवति पर्जन्यः यज्ञः कर्म समुद्भवः One more time. अन्नात् भवन्ति भूतानि पर्जन्यादन्नसम्भवः यज्ञात् भवति पर्जन्यः यज्ञः कर्म समुद्भवः Very good. Hari Om. Tat Sat.